भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हमने षष्ठी विभक्ति रूपों का अभ्यास किया। इस पाठ में सप्तमी विभक्ति के रूपों के बारे में जानकारी प्राप्त करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। वयं पूर्वतनेषु बहुषु पाठेषु विभक्तीनाम् अभ्यासं कुर्वन्तः आस्म। विशेषतया पूर्वतनपाठे षष्ठी विभक्तेः अभ्यासं कुर्वन्तः आस्म। तत्र सम्बन्धवाचकषष्ठीं ज्ञातवन्तः। निर्धारणे षष्ठी इति विषयं वयं जानन्तः आस्म। तादृशानि वाक्यानि उक्तवन्तः, यथा पाण्डवानां ज्येष्ठः युधिष्ठिरः। तादृशानि वाक्यानि। इदानीं पुनस्मरण निमित्तं भवन्तः कानिचित् वाक्यानि वदन्तु। भवान् आरम्भं करोतु। वृक्षाणां पिप्पलवृक्षः श्रेष्ठः। गृहाणां बृहस्पतिगृहः विशालः। खगानां श्रेष्ठः गरुडः। उत्तमम्। देशानां भारतं श्रेष्ठम्। भारतीय राष्ट्रपतीनां प्रथमः राधाकृष्णन् महोदयः। राजनीतिज्ञानां चाणक्यः श्रेष्ठः। फलानाम् आम्रफलं रुचिकरम्। उत्तमम्। नाटकानाम् अभिज्ञानशाकुन्तलं रम्यम्। भाषाणां संस्कृतभाषा मधुरा। कथानां पंचतन्त्रकथाः रमणीयाः। पुनः वदतु। कथानां पंचतन्त्रकथाः रमणीयाः। उत्तमम्। नगराणां बेङ्गलूरु सुन्दरः। सुन्दरम्। पुनः वदतु। नगराणां बेङ्गलूरु सुन्दरम्। कवीनां कालिदासः श्रेष्ठः। फलानां दाडिमं रुचिकरम्। बहु समीचीनम्। पुष्पाणां कमलं मनोहरम्। ऋतूनां वसंत ऋतुः सुखकरः। पुराणानां महाभारतं बृहत्। उत्तमम्। एतावता भवन्तः शब्दानां षष्ठी विभक्ति रूपाणि सम्यक् ज्ञातवन्तः। तेषां प्रयोगप्रकारमपि ज्ञातवन्तः। इतः परं वयं सप्तमी विभक्तेः अभ्यासं कुर्मः। वयं सप्तमी विभक्तेः प्रयोगं कुत्र कुर्मः? पूर्वं भवन्तः ज्ञातवन्तः एव, तथापि स्मरणार्थं कानिचित् वाक्यानि वदामः। यथा हस्ते घटी अस्ति। घटी हस्ते अस्ति। अहं नगरे वासं करोमि। मूर्तिः विद्यालये अध्ययनं करोति। एतादृशवाक्यानि। इदानीं पुनः स्मरणार्थं वयं सर्वे एकमेकं वाक्यं वदामः, यत्र सप्तमी विभक्ति रूपं भवेत्। भवती आरम्भं करोतु। ललाटे कुङ्कुमम् अस्ति। उत्तमम्। हस्ते कङ्कणम् अस्ति। नद्यां मीनाः सन्ति। अहं विद्यालये क्रीडामि। समीचीनं। सावधानेन वदन्तु। वृक्षे पर्णानि सन्ति। फले बीजानि सन्ति। पत्रिकायां वार्ता अस्ति। हस्ते रेखाः सन्ति। उद्याने बहूनि पुष्पाणि सन्ति। मुखे नासिका अस्ति। लतायां पुष्पाणि सन्ति। रेखायां बिन्दवः सन्ति। तडागे कमलानि सन्ति। मम स्यूते लेखनी अस्ति। कक्षायां छात्राः सन्ति। कोशे धनम् अस्ति। पुस्तके अनेकानि चित्राणि सन्ति। उत्तमम्। वने पशवः सन्ति। आकाशे मेघाः सन्ति। मम गृहे दूरदर्शनम् अस्ति। आधार या अधिकरण में सप्तमी विभक्ति का प्रयोग होता है। सप्तमी विभक्ति रूपाणि भवन्तः सम्यक् जानन्ति। इदानीम् एतद्विषये वयम् अन्यमेकम् अभ्यासं कुर्मः।
अत्र केचन शब्दाः सन्ति एतेषां सप्तमी विभक्ति रूपं वदामः वयम् इदानीं नीति विषयाः सन्ति नीति विषयाः कुत्र सन्ति ग्रन्थः ग्रन्थे सन्ति नीति विषयाः ग्रन्थे सन्ति ग्रन्थः कुत्र अस्ति ग्रन्थः ग्रन्थालये अस्ति उत्तमम् ग्रन्थालयः कुत्र अस्ति प्रकोष्ठः कुत्र अस्ति उत्तमम् इदानीम् एतेषां सर्वेषां शब्दानां साहाय्येन एकं दीर्घं वाक्यं वदामः यथा विद्यालये प्रकोष्ठे ग्रन्थालये ग्रन्थे नीतिविषयाः सन्ति नीतिविषयाः कुत्र सन्ति वदन्तु विद्यालये प्रकोष्ठे ग्रन्थालये ग्रन्थे नीतिविषयाः सन्ति इदानीं द्वितीयम् अभ्यासं कुर्मः अत्र सर्वे नपुंसकलिङ्गशब्दाः सन्ति बीजानि बीजानि सन्ति बीजानि कुत्र सन्ति बीजानि फले सन्ति वदन्तु बीजानि कुत्र सन्ति बीजानि फले सन्ति फलं कुत्र अस्ति फलं सस्ये अस्ति फलं सस्ये अस्ति पुनः वदन्तु फलं सस्ये अस्ति सस्यं कुत्र अस्ति सस्यम् उद्याने अस्ति उद्यानं कुत्र अस्ति उद्यानं जयनगरे अस्ति जयनगरं कुत्र अस्ति जयनगरं बेंगलुरुनगरे अस्ति उत्तमम् इदानीम् एतेषां सर्वेषां साहाय्येन दीर्घं वाक्यं वदामः आरम्भं कुर्वन्तु बेंगलुरुनगरे जयनगरे उद्याने सस्ये फले बीजानि सन्ति बीजानि कुत्र सन्ति ज्ञातवन्तः खलु आम् ज्ञातवन्तः इदानीं तृतीयः अभ्यासः अत्र सर्वे आकारान्त स्त्रीलिंग शब्दाः सन्ति एका पिपीलिका अस्ति पिपीलिका कुत्र अस्ति वदन्तु शाखायाम् अस्ति आकारान्त स्त्रीलिंग शब्दः पुनः वदन्तु पिपीलिका कुत्र अस्ति पिपीलिका शाखायाम् अस्ति शाखा कुत्र अस्ति शाखा लतायाम् अस्ति लता कुत्र अस्ति लता वाटिकायाम् अस्ति वाटिका कुत्र अस्ति वाटिका पाठशालायाम् अस्ति इदानीं भवन्तः दीर्घं वाक्यं वदन्ति वा वदन्तु पाठशालायाम् वाटिकायाम् लतायाम् शाखायाम् पिपीलिका अस्ति इदानीं चतुर्थम् अभ्यासं कुर्मः काचित् अधिकारिणी अस्ति अधिकारिणी अस्ति अधिकारिणी प्रदर्शिन्याम् अस्ति अधिकारिणी कुत्र अस्ति अधिकारिणी प्रदर्शिन्याम् अस्ति प्रदर्शिनी कुत्र अस्ति प्रदर्शिनी वीथ्याम् अस्ति वीथी कुत्र अस्ति वीथी विपण्याम् अस्ति विपणिः कुत्र अस्ति विपणिः नगर्याम् अस्ति तर्हि दीर्घं वाक्यं वदामः वदन्तु नगर्याम् विपण्याम् वीथ्याम्
वीथ्यां प्रदर्शिन्यां अधिकारिणी अस्ति। एक ही वाक्य में अनेक सप्तमी विभक्ति के रूपों का प्रयोग भी हो सकता है। सप्तमी विभक्ति रूपाणि भवन्तः सम्यक् ज्ञातवन्तः। एतानि सर्वाणि एकवचन रूपाणि। बहुवचन रूपाणि कथं भवन्ति इदानीं जानीमः। अहं कानिचित् वाक्यानि वदामि। पुस्तकानि सन्ति। पुस्तकानि। पुस्तकेषु पुस्तकेषु पाठाः सन्ति। पाठेषु अभ्यासाः सन्ति। ग्रन्थेषु विषयाः सन्ति। जनाः नगरेषु वासं कुर्वन्ति। पक्षिणः वृक्षेषु निवसन्ति। एतादृशानि वाक्यानि इदानीं भवन्तः वदन्तु। भवती वदतु। स्यूतेषु पुस्तकानि सन्ति। कक्षासु छात्राः सन्ति। फलेषु बीजानि सन्ति। उत्तमम्। नगरेषु मन्दिराणि सन्ति। विद्यालयेषु प्रयोगशालाः सन्ति। वृक्षेषु खगाः सन्ति। समीचीनम्। विद्यालयेषु अनेकाः बालिकाः सन्ति। ग्रामेषु कृषिक्षेत्राणि सन्ति। कृषिक्षेत्रेषु कृषकाः सन्ति। मन्दिरेषु भक्ताः देवं नमन्ति। बहु समीचीनम्। देशेषु बहुजनाः वसन्ति। वनेषु जन्तवः सन्ति। नगरेषु अनेकानि गृहाणि सन्ति। समीचीनम्। वनेषु मृगाः सन्ति। वाटिकासु सस्यानि सन्ति। वृक्षेषु फलानि सन्ति। जनाः वित्तकोशेषु धनं स्थापयन्ति। उत्तमम्। वेदेषु सद्विचाराः सन्ति। मार्गेषु वाहनानि सन्ति। गृहेषु जनाः वसन्ति। नदी लेखनी गौरी एते सर्वे ईकारान्त शब्दाः। ईकारान्त शब्दानां सप्तमी बहुवचने रूपं नदीषु। लेखनी इत्यस्य लेखनीषु। गौरी देवी एवं सप्तमी विभक्ति बहुवचन रूपाणि भवन्ति। वयं पूर्वतन पाठेषु इकारान्त उकारान्त शब्दानपि ज्ञातवन्तः। यथा गिरिः। किमन्तः शब्दः गिरिः? इकारान्तः शब्दः। कविः इकारान्तः शब्दः। रविः एवमेव उकारान्त शब्दाः सन्ति। यथा विष्णुः। किमन्तः शब्दः? उकारान्तः शब्दः। शम्भुः उकारान्तः शब्दः। एतेषां शब्दानामपि सप्तमी विभक्ति एकवचन रूपं बहुवचन रूपं च जानीमः। गिरिः सप्तमी एकवचनं गिरौ। गिरिः गिरौ। कविः कवौ। कविः कवौ। विष्णुः विष्णौ। विष्णुः विष्णौ। शंभुः शंभौ। एकवचन रूपाणि एवं भवन्ति। विष्णौ शंभौ एवं रूपाणि भवन्ति। बहुवचन रूपाणि गिरौ गिरिषु। कवौ उत्तमं। भवन्तः सम्यगेव जानन्ति। कवौ कविषु।
विष्णौ विष्णुषु, शंभौ शंभुषु, एवं रूपाणि भवन्ति। वयं ऋकारान्त शब्दमपि ज्ञातवन्तः, यथा पिता, माता इत्यादयः शब्दाः। पितृ शब्दस्य सप्तमी एकवचनं भवति पितरि। पितरि बहुवचनं पितृषु। माता ऋकारान्त शब्दः, सप्तमी एकवचनं किं भवति? मातरि। उत्तमम्। बहुवचनं मातृषु। मातृषु। एवं रूपाणि भवन्ति। एतेषां सर्वेषां वाक्ये कथं प्रयोगः भवति इति इतः परं जानीमः। गिरौ वृक्षाः सन्ति, गिरिषु आश्रमाः भवन्ति, एतादृशवाक्यानि भवन्ति। भवन्तः कानिचित् वाक्यानि वदन्तु। गिरिषु शैत्यम् अधिकं भवति। समीचीनम्। पितरि बलम् अस्ति। समीचीनम्। विष्णौ दिव्यशक्तिः अस्ति। कविषु कवित्वशक्तिः अस्ति। मातरि मम विश्वासः अस्ति। मम मातरि चातुर्यम् अस्ति। उत्तमम्। मम पितरि प्रीतिः अस्ति। इकारांत पुल्लिंग शब्दों के सप्तमी विभक्ति एक वचन में हरौ, गिरौ आदि रूप होते हैं। उकारांत पुल्लिंग शब्दों के सप्तमी एक वचन में विष्णु, प्रभव आदि रूप होते हैं। ऋकारांत शब्दों के सप्तमी एक वचन में तो पितरि, मातरि आदि रूप होते हैं। वयम् इदानीम् एकं सुभाषितं शृणुमः। संतप्तायसि संस्थितस्य पयसो नामापि न श्रूयते युक्ताकारतया तदेव नलिनीपत्रस्थितं राजते स्वात्यां सागरशुक्तिसङ्कुटगतं तज्जायते मौक्तिकम् प्रायेण अधममध्यम उत्तमगुणः संसर्गतो जायते प्रायेण अधममध्यम उत्तमगुणः संसर्गतो जायते संतप्तायसि संस्थितस्य पयसो नामापि न श्रूयते युक्ताकारतया तदेव नलिनीपत्रस्थितं राजते स्वात्यां
जायते मौक्तिकम् प्रायेण अधम मध्यम उत्तम गुणः संसर्गतो जायते प्रायेण अधम मध्यम उत्तम गुणः संसर्गतो जायते सुभाषितस्य अर्थः कश्चन जलबिन्दुः कुत्र कुत्र तिष्ठति चेत् कीदृशं रूपं प्राप्नोति इति अस्मिन् सुभाषिते आरंभे वर्णितम् अस्ति। जलबिन्दुः यदि संतप्ते अयसि तिष्ठति तर्हि सः तत्र एव विलीनः भवति। सः कुत्र गतः इत्येव न ज्ञायते, तस्य नामापि न श्रूयते। सः एव जलबिन्दुः यदि नलिनी पत्रस्य उपरि तिष्ठति तर्हि सः मुक्ता इव विराजते। सः एव जलबिन्दुः यदि स्वाति नक्षत्रे सागर शुक्ति संपुटे तिष्ठति तर्हि मौक्तिक रूपेण परिवर्तनं प्राप्नोति। एवं उक्त्वा अनन्तरं सुभाषितकारः वदति वस्तुनः उत्तमत्वम् अधमत्वं मध्यमत्वं वा संसर्गतः जायते। तत्तद् वस्तु कस्य पार्श्वे तिष्ठति तदनुसारं तस्य मूल्यं परिवर्तते। एवमेव मनुष्यः अपि कस्य सहवासे तिष्ठति तदनुसारं गुणान् प्राप्नोति। यदि दुर्जनानां सहवासे तिष्ठति तर्हि सः अपि दुर्जनः भवति। यदि सत्पुरुषाणां सहवासे तिष्ठति तर्हि सः अपि सत्पुरुषः भवति। अतएव सहवासः अत्यन्तं प्रधानः। सत्पुरुषाणामेव सहवासः अस्माभिः करणीयः। सुभाषित का अर्थ, जब अग्नि में तप्त लोहे पर जल का एक बिंदु गिरता है तब उन जल बिंदु का अस्तित्व ही नष्ट हो जाता है, किंतु वही जल बिंदु जब कमल के पत्ते पर गिरता है तो वह मोती के आकार में शोभायमान होता है। वही जल बिंदु स्वाति नक्षत्र में सागर की सुक्तियों का संसर्ग पाकर मोती बन जाता है। इसीलिए सुभाषितकार ने कहा है कि उत्तम, मध्यम और अधम गुण संसर्ग से ही उत्पन्न होते हैं। धन्यवादः। नमो नमः। इसी के साथ ये पाठ समाप्त होता है। अगले पाठ में फिर मिलेंगे, तब तक धन्यवाद।